भाषस्तवे शिवान्यरत्तदान्तरमाहितं से पुरसञ्जगत् शिवेन वचसात्ताय साक्षावदामसि यथा नस्तरममिज्जगदेष्टवं सुमना अदत् अध्यावोदविधिभक्ता पदमोदयञ्जावशक अहेकष्टधर्मान् जन्मयन् सर्वास्त्यादुधार्यः असौम्यस्ताम्रो अरुणोदवभ्रस्तमङ्गलः ये क्षेमाकुरुद्रा अभिलायक्षसुदास्ता सरोमेशागम् असव्यावसर्पते नीलग्रीवो विलोहितः उदेनं गोपा अदशन्नदशन्नदहार्यः उदेनं विश्वाभूतादशदष्टापटयातिनः नमो अस्तु नीलग्रीवाय शास्त्राक्षयमीडशे अथो ये अस्तु तत्त्वानो हन्तेभ्यो नमः प्रपञ्चतत्परस्तु भयोरात्रियोग्या याचते अस्ति नमः परातो भगवोम अवदन्त्यधनस्पगं सहस्राक्षते सदे निषेधिशल्यानां घाशपानस्तमना भव विद्यन्तरक्कवर्तिनां विसञ्जापाणभागं उत अनेशब्दस्ते शव आभुरस्तरशङ्कुलिः याते हेतरमे भस्तमास्ते बभूवते नमः यास्ता विष्णुदस्तमयक्ष्मया परिभुरम् नमस्ते अस्मायुभायानामताय दुष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्वामनक्तविश्वतः अतो यदस्तभावे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालान्तिकाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे श्रीनाथ्ये निशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां नमस्तस्मिञ्जराय कृषेमते पतीनां पतये नमो नमो भवृषाय विद्याधिने पतये नमो नमो योपवीतने पश्चानां पतये नमो नमो भवस्महे तेजकलां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां हत्यायमनानां पतये नमो नमो रोहिताय स्तपते वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिज्यकक्षाणां पतये नमो नमो विवस्कृताय औषधीनां पतये नमो नमो उच्चेर्घोषाय कण्ठे पत्नीनां पतये नमो नमः कृत्वदीताय तापते हत्वनां नमस्तहमानाय विद्यादिनां व्याधिनीनां पतये नमो नमः भगवाय निशङ्किणे स्तेनानां पतये नमो नमो निशङ्किणे श्रीमते तस्कराणां पतये नमो नमो मज्जते परिमज्जते स्तायूनां निचेरवे परिचरायारण्यानां पतये नमो नमः स्त्रिगाविभ्यो विगावं सन्ध्यामस्तदां पतये नमो नमो शिवभ्यो रक्तत्तरभ्यप्रगन्तानां नमो श्रीशिने गिरिजनाय कुलञ्चानां पतये नमो नमः ईशवभ्यादिभ्यश्च नमो नमः स्थानेभ्यः पितृधानेभ्यश्च नमो नमः आयच्छद्भ्यश्च नमो नमो स्यद्भ्यो विद्यभ्यश्च नमो नमः एभ्यश्च नमो नमः स्तवभ्यो जाग्रद्भ्यश्च नमो नमः स्थितभ्यो दामभ्यश्च नमो नमः स्तभाभ्यस्तदामदिभ्यश्च नमो नमः यावस्तमदिभ्यश्च नमो नमः यातिनीभ्यो विविध्यन्तेभ्यश्च नमो नमः गुणाभ्यश्च गुणमदेभ्यश्च नमो नमः वृक्षेभ्यश्च